ध्यानं सिन्दूरारुणविग्रहां तृणयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नशशकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नखडस्थरक्तचरणां ध्यायेत् परमम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिधिरावृतां मयूखैः अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत् पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततम् अभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुत्तां सर्वसन्पत्प्रदात्रीं सा कुङ्कुमविलेपनां मलितचुम्बी कस्तूरिकां समन्दहसितेक्षणां ससरचापा पाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमालयभूषां परां जपकुसुमपाशुरां जपवितौ स्मरेत् अम्बिकाम्